ओम श्री परमात्मने नमः ओम श्री परमात्मने नमः अथद था महाप्राणा थद जॉइन चर्च चली अथद द्वितीयो द्विती थी इस लॉन्ग नॉट द्वितीयो बट द्वितीयो ध्यायह ध्या महाप्राणा अथ द्वितीयो ध्यायह अथ द्वितीयो ध्यायह सांख्य योगः ख्य महाप्राणा सांख्य योगः महा यो संजय उवाच कौन से संजय उवाच Not you, but U. Sanjaya Uvacha. Tam Tatha. Tha Mahaprana. Tam Tatha. Kripaya Vishtam. Kri. R. Okay, not RU or r Kripaya Vishtam. Sha like in Shanmukha. Kripaya Vishtam. Ashru. It is not ashru Ashru.

उवाच मधुसूदनः धु महाप्रण मधुसूदनः द प्लेन् द नो नोस्टे सोन् दट् उवाच मधुसूदनः ॐ श्रीपरमात्मने नमः अथ द्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तम तथा कृपया विष्ट अश्रुपूर्णकुले क्षण विषीद वाक्यम उवाच मधुसूदन चैप्टर टू योगा ऑफ नॉलेज संजय सेड श्री कृष्ण स्पोक दीज वर्ड्स टू अर्जुन हू वॉज दस फिटियस्ली शेडिंग टीयर्स ओवरकम विद ग्रीफ रिंडवाध्याय సాంఖ్యయోగం సంజయుడన్నాడు ఈ విధంగా దుఃఖంతో నిండిన హృదయం కలవాడు కన్నీళ్లతో నిండిన కన్నులు కలవాడు అయిన అర్జునుణ్ణి చూసి ఈ విధంగా శ్రీకృష్ణుడు పలికాడు ఓం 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 శ్రీ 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 పరమాత్మనే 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 ॐ श्री परमात्मने नमः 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 अथ द्वितीयोऽध्यायः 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 साङ्ख्ययोगः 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 सञ्जय उवाच तं तथा कृपयाविष्टम् सञ्जय उवाच तं तथा कृपया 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 विष्टम् अश्रुपूर्णाकुलेक्षणम् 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 सञ्जय उवाच तं तथा कृपया कृपयाविष्टम् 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 अश्रुपूर्णाकुलेक्षणम् सञ्जय उवाच तम् तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदम् वाक्यम् विषीदन्तमिदम् वाक्यम् विषीदन्तमिदम् वाक्यम् विषीदन्तमिदं वाक्यम् विषीदन्तमिदम् वाक्यम् विषीदन्तमिदम् वाक्यम् विषीदन्तमिदम् वाक्यम् विशीदन्तमिदम् वाक्यम् विषीदन्तमिदं वाक्यम् विषीदन्तमिदम् वाक्यम् उवाच मधुसूदनः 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 विषी वाक्यम् उवाच मधुसूदनः विषि वाक्यम् उवाच मधुसूदनः विशि क्यम् उवाच मधुसूदनः विशि दन्तमिदं वाक्यम् उवाच मधुसूदनः विषी दन्तमिदं वाक्यम् उवाच मधुसूदनः विशि दन्तमिदं वाक्यम् उवाच मधुसूदनः विशि दन्तमिदं वाक्यम् उवाच मधुसूदनः विशि दन्तमिदं वाक्यम् उवाच मधुसूदनः विषीदन्तमिदम् वाक्यम् उवाच मधुसूदनः वाक्यम् उवाच मधुसूदनः ॐ श्रीपरमात्मने नमः अथ द्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः ॐ श्रीपरमात्मने नमः अथ द्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदम् वाक्यम् उवाच मधुसूदनः ॐ श्रीपरमात्मने नमः अथ द्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदम् वाक्यम् उवाच मधुसूदनः ॐ परमात्मने नमः अथ द्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदम् वाक्यम् उवाच मधुसूदनः ॐ श्रीपरमात्मने नमः अथ द्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदम् वाक्यम् उवाच मधुसूदनः ॐ परमात्मने नमः अथ द्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदम् वाक्यम् उवाच मधुसूदनः ॐ श्रीपरमात्मने नमः अथ द्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं निषीदन्तमिदं वाक्यम् उवाच मधुसूदनः ॐ श्रीपरमात्मने नमः अथ द्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विशीदन्तमिदं वाक्यम् उवाच मधुसूदनः ॐ श्रीपरमात्मने नमः अथ द्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदम् वाक्यम् उवाच मधुसूदनः ॐ श्रीपरमात्मने नमः अथ द्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदम् वाक्यम् उवाच मधुसूदनः